न बुद्धिभेदम् जनयेत् अज्ञानाम् कर्मसङ्गिनाम् जोषयेत् सर्वकर्माणि विद्वान्युक्तः समाचरन् न बुद्धिभेदम् जनयेत् अज्ञानाम् कर्म संगिनाम जोशयेत सर्व कर्माणि विद्वान युक्तः समाचरन न बुद्धि भेदं जनयेत न बुद्धि भेदं अज्ञानां कर्म संगिनाम अज्ञानां कर्माणि जोषये सर्वकर्माणि विद्वान् युक्त समाचरन् विद्वान् युक्त समाचरन् न बुद्धिभेदन् जनयेदज्ञानाम् कर्म सङ्गिताम् न बुद्धिभेदन् जनयेदज्ञा सर्वकर्माणि विद्वान् युक्तः समाचरन् कर्मसङ्गिनां कर्मसङ्गिनाम् सर्वकर्माणि विद्वान् युक्तः समाचरन् न बुद्धिभेद